हरि ओम नमो नमः। अस्माभिः प्रकृतिभावस्य कानिचन सूत्राणि अधीतानि, इतोपि कानिचन अवशिष्टानि सन्ति, तेषां विचारः क्रमेण अधुना क्रियते। अहं स्लैड् शेर् करोमि। इन्द्रे च इति सूत्रम् अस्माभिः अधीतम्। इन्द्रे च इत्यत्र किम् आसीत् तत् पश्यामः। इन्द्रे च इति सूत्रं, तस्य अर्थः गोः इति शब्दस्य अवङ् इति आदेशः स्यात् कदा इन्द्रे शब्दे परे। यदि इन्द्र शब्द परे वर्तते तदा गोः इति शब्दस्य कृते अवङ् इति आदेशः भवति। यचो यवायावः प्राप्तः आसीत् तस्य निषेधात्मकम् अवङ् स्फोटायनस्य इति अपि आयाति, तस्यापि निषेधार्थम् इति सूत्रम् आयाति। इन्द्रे च अपवादात्मकम् इदं सूत्रमस्ति। तेन गवेन्द्र इति रूपं भवति। तत् कथं भवति, तस्य सम्यक्तया अभ्यासः अस्माभिः कृतः। अधुना अग्रिमं सूत्रं प्रति गच्छामः। अग्रिमं सूत्रं प्लुत संज्ञाविधायकं भवति। प्लुत ह्रस्वः दीर्घः प्लुतः इति स्वराः भवन्ति खलु। ह्रस्वः एकमात्रो भवेद्ह्रस्वो, द्विमात्रो दीर्घ उच्यते, त्रिमात्रस्तु प्लुतो ज्ञेयः, व्यञ्जनश्चार्धमात्रकम् इति एका परिभाषा वर्तते अथवा कारिका वर्तते। तत्र ह्रस्वः कः, दीर्घः कः, प्लुतः कः इति उक्तमस्ति। यदि एकस्य स्वरस्य एकमात्रा भवति, कस्यचन स्वरस्य एकमात्रा अस्ति चेत् सः ह्रस्वः। यदि द्विमात्रिकः कश्चन अस्ति चेत् तस्य दीर्घ इति संज्ञा भवति। तत् संज्ञार्थक अपि सूत्राणि तत्र भविष्यन्ति अग्रे। सुबन्तप्रकरणे पुनः अयं विषयः आयाति, तत्र स्पष्टं भविष्यति। अधुना प्लुतविषये एकं सूत्रं वर्तते, प्लुतसंज्ञाविधायकं। तद्विषये किञ्चित् पश्यामः। सूत्रमस्ति दुराद्धुते च इति सूत्रं। वस्तुतः दुरात् हूते च इति सूत्रम्। आह्वयति इति शब्दः अस्ति खलु, धातुः अस्ति आह्वयति, टु कॉल। मूलधातुः अस्ति हू, हुते नाम आह्वान करना, ऐसा अर्थ। सो यदि दुरात् हुते इति वर्तते चेत् तत्र दुरात् संबोधने वाक्यस्य टेः प्लुतो वा। अधुना टे संज्ञक किं सूत्र आसीत्, केन सूत्रेण टे संज्ञा क्रियते, स्मर्यते वा? टे संज्ञा विधायकं सूत्रं किम्? सूत्रार्थं बोधयामि, तेन सूत्रं मनसि आयात्। अचां मध्ये यः अन्त्यः स आदिर्यस्य तत् टे संज्ञं स्यात् इति सूत्रार्थः आसीत्। कुत्र अधीतः अयं विषयः? मनीषा, शकन्धुः, कर्कन्धुः, अयं विषयः तत्र आगतः। स्मर्यते वा? अचोन्त्यादिति, अचोन्त्यादिति, अचोन्त्यादिति तत्सूत्रं टी संज्ञा प्रतिपादकम् अस्ति। अस्तु, अत्र किम् उक्तं? सूत्रार्थः कः? दुरात् संबोधने वाक्यस्य यः टी भागः, सः टी भागः प्लुतसंज्ञक स्यात्। कदा? विकल्पेन। एकदा सः प्लुतभागः भविष्यति, यदि इच्छते चेत् प्लुतभागः क्रियते, न इच्छते चेत् तथा स्थापयामः। उदाहरणं किम्? आगच्छ कृष्ण अत्र गौश्चरति। हे कृष्ण अत्र गौश्चरति। इदम् उदाहरणं। हे कृष्ण आगच्छ नाम किं? भगवान् श्रीकृष्णः गवां चारणार्थं वने गतवान्, किन्तु ते खेलने मग्नाः जाताः सर्वेपि। अधुना तस्मिन् एव वेलायां
सर्वाः अपि गावः कुत्रचन चरन्तः गताः, चरन्ति गताः। अधुना किं कुर्मः इति प्रश्नः। सर्वैः अन्वेषणम् आरब्धम्। एकः कश्चन तेषु कश्चन मित्रं सः अपरे स्थाने गतः, तया अथवा तेन सा गोः दृष्टा। तदा सः आह्वयति कृष्णं, हे कृष्ण, लब्धा गोः, आगच्छ कृष्ण, अत्र गौश्चरति। अरे वो गाय यहाँ चर रही है, हम कहाँ कोई और ही ढूंढ रहे थे। तो वो आवाज लगाता है आगच्छ कृष्ण इति। अधुना तत्र कृष्ण इत्यत्र टी भागः कः? नकार उत्तर अकारः। टी भागः कथम् अवगन्तव्यः? तस्मिन् विषये अस्माभिः अचोन्त्यादिटि इति सूत्रम् अधीतम्। अचोन्त्यादिटि इति सूत्रं किं वदति? अचां मध्ये यः अन्त्यः भवति। अधुना अन्त्यः कः? कृष्ण इत्यत्र कृ इति एकः स्वरः, अकार इति अपरः स्वरः, अन्त्यस्वरः वर्तते। तस्य अन्त्यस्वरस्य टी संज्ञा भवति चेत् अधुना आगच्छ कृष्ण इत्यत्र नकार उत्तर यः अकारः सः टी संज्ञक अस्ति, तस्य प्लुत संज्ञा विकल्पेन भवति इति अर्थः। सूत्रार्थः अवगतः? सरलः अस्ति। यदि संबोधने यदि कश्चन दूरात् आह्वयति, तदा यद् वाक्यं वर्तते, वाक्यस्य यत् टी भागः वर्तते, तस्य प्लुत संज्ञा विकल्पेन भवति। एवं अर्थः। जब किसी ने आवाज दिया हो, उस समय जिसको आवाज दिया गया है, उस शब्द का जो टी भाग है ना, उसकी प्लुत संज्ञा विकल्प से हो जाएगी। इतना सरल अर्थ है। ठीक है, अभी प्लुत संज्ञा कर दी, इसका फल क्या है उसके विषय में अभी देखते हैं। प्लुत प्रगृह्य अचिनित्यम इति अग्रिमं सूत्रम्। 50 सूत्राणि अस्माभिः अधीतानि। 50 प्लुत प्रगृह्य अचिनित्यम, अस्य अर्थः कः? एते नामके प्लुत संज्ञकाः तथा प्रगृह्य संज्ञकाः अचिपरे सति प्रकृत्या स्युः। प्रकृत्या स्युः नाम किं? ते प्रकृतिभावाः भवेयुः इति अर्थः। अधुना किम् उदाहरणं पश्यामः पुनः। आगच्छ कृष्ण, अत्र गौश्चरति। अत्र एक निमेषम्। कृष्ण अत्र नकार उत्तर यः अकारः अस्ति, तस्य टी संज्ञा वर्तते। टी संज्ञक यः वर्णः तस्य दुराद्धुते च अनेन सूत्रेण विकल्पेन प्लुत संज्ञा भवति। प्लुत संज्ञाया दर्शनार्थं तत्र किं स्थाप्यते? नाम त्रयः इति शब्दः तत्र स्थाप्यते। अस्तु, यदा यदा त्रीन् पश्यामः तदा अवगच्छामः तस्य प्राक् यः स्वरः वर्तते सः प्लुतः अस्ति इति। अस्तु, अधुना प्लुत संज्ञा तु अनेन कृता, तस्य फलं किं? या संज्ञा सा फलवती भवति इति तत्र प्रसिद्धा परिभाषा। या संज्ञा सा फलवती। प्लुत संज्ञायाः फलं किम्? अधुना तत् फलविधायकम् इदं सूत्रं। यत् प्लुत संज्ञक भवति, यत् प्रगृह्य संज्ञकं भवति, तस्य पुरतः यदि अच् आगच्छति, स्वरः आयाति, तदा नित्यं प्रकृतिभावः भवति इति अर्थः। नित्यं प्रकृतिभावः भवति। तेन किम्? आगच्छ कृष्ण प्लस अत्र प्लुत संज्ञक वर्णः अस्ति अ, अग्रे अकारः आगतः, स्वरः आगतः, तेन किं भविष्यति? अत्र प्रकृतिभावः भविष्यति इति अर्थः।
तस्यैव अत्र किञ्चित् विस्तारः कृतः। प्लुतसंज्ञकात् तथा प्रगृह्यसंज्ञकात् अचिपरे सति प्रकृतिभावः भवति इति अर्थः। अस्यैव सूत्रस्य किञ्चित् सरलार्थः अत्र स्थापितः। उदाहरणं किम्? आगच्छ कृष्ण, अत्र गौश्चरति, अत्र नकारोत्तर अकारः अस्ति, पुनः तस्य पुरतः अत्र इत्यत्र विद्यमानः अकारः अपि अस्ति। अकार अकार किं भवेत्? अकस्सवर्णे दीर्घः इत्यनेन सूत्रेण दीर्घादेशः प्राप्नुयात्। दीर्घादेशे प्राप्ते सति किं भवति? दुराद्धुते च इति सूत्रेण नकार उत्तर यः अकारः तस्य प्लुत संज्ञा क्रियते दुराद्धुते च इति सूत्रेण। प्लुत संज्ञायाः फलं किं? प्लुत प्रगृह्य अचि नित्यम्, अनेन सूत्रेण प्रकृतिभावः क्रियते। अस्तु, अधुना अयं प्लुतः विकल्पेन भवति। यदा विकल्पेन भवति नाम प्लुत यदा नास्ति तदा किं भवति? साक्षात् अकस्सवर्णे दीर्घः। यदा प्रकृतिभावः अस्ति तत्र सन्धिकार्यं न भविष्यति। यदि प्रकृतिभावः विकल्पेन अस्ति नाम यस्मिन् पक्षे प्रकृति प्लुतभावः नास्ति, प्लुतसंज्ञा नास्ति, तस्मिन् पक्षे दीर्घादेशः भवति। तेन किम्? आगच्छ कृष्णात्र गौश्चरति इति रूपं भविष्यति, रूपद्वयम्। प्रकृतिभावपक्षे सन्धिकार्यं न भविष्यति। प्रकृति अभाव पक्षे, प्रकृतिभाव अभाव पक्षे तत्र सन्धिकार्यं तु भवति, दीर्घादेशः भवति इति अर्थः। एतयोः सूत्रयोः विषये संशयः अस्ति? अस्ति चेत् पृच्छन्तु। अन्म्यूट् कृत्वा पृच्छन्तु। सारी प्रगृह्य तस्य अर्थं किम्? प्रगृह्य तद्विषये इतोपि अग्रिमं सूत्रम् अस्ति, तत् वदिष्यामि। ओके, सारी No problem. I'm about to explain that. Okay. Anything else? Nothing, right? Okay, then let me move to next sutra. हाँ, एतत् आगतम् अधुना। प्रगृह्य संज्ञा विधायकं सूत्रम्। ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रम्। ईदूदे द्विवचनं प्रगृह्यम्। अस्य अर्थं पश्यामः। ईत् ऊत् एदन्तं द्विवचनं प्रगृह्यं स्यात्। सरलं सूत्रम्, अतिशय सरलं वर्तते। प्रगृह्य संज्ञा कस्य कस्य भवति इति चेत् उच्यते यदि शब्दः द्विवचनान्तः अस्ति, द्विवचनान्ते अपि दीर्घ इकारान्त यदि अस्ति, दीर्घ उकारान्त यदि अस्ति, एकारान्त यदि अस्ति चेत् तस्य प्रगृह्य इति संज्ञा भवति। अवगतं? सरलम। जिस शब्द का द्विवचन दीर्घ इकारांत है, दीर्घ उकारांत है तथा एकारांत है। उदाहरणं किं? हरि इति। हरिः हरि इति द्विवचनं खलु। सः हरि शब्द तस्य प्रगृह्य संज्ञा भवति। विष्णुः विष्णु अथवा गुरुः गुरु द्विवचनान्त शब्द गुरु शब्द तस्यापि प्रगृह्य संज्ञा भवति। रमा रमे रमाः, रमां रमे रमाः द्विवचनं किम् अस्ति? रमे एकारान्त अस्ति। रमे इति शब्दस्य द्विवचनान्त रूपस्य प्रगृह्य संज्ञा अनेन सूत्रेण क्रियते। सरलमस्ति। ईत् ऊत् एत् इति सूत्रे स्थापितैः। ईदूदेद् किन्तु कीदृशं स्यात्? द्विवचनं। यदि द्विवचनम् अस्ति, द्विवचन संबंधी यदि ईत् अस्ति, ऊत् अस्ति, एत् अस्ति चेत् तेषां प्रगृह्य संज्ञा भवति इति अर्थः। सरलमस्ति। तेन किं?
हरि प्लस एतौ इत्यत्र एषः हरि एषः हरि एतौ हरि इति तस्य अर्थः। तथैव विष्णु इमौ इमौ विष्णु अमु गंगे इति अस्मत् सर्वनाम्ना रूपाणि तत्र उपयुज्यन्ते। अमु गंगे। अस्तु, अधुना एतत् प्रगृह्यसंज्ञा किमर्थम् आनीता तस्य कृते पुनः सूत्रमस्ति, सूत्रं नास्ति, उदाहरणमस्ति। हरि एतौ। हरि एतौ इत्यत्र किं प्राप्नोति, किं सूत्रं प्राप्नुयात्? सर्वप्रथमम् अन्म्यूट् कृत्वा वदन्तु। तेन Sure, sir. It will be Haryetau. किं सूत्रं, किं कः आदेशः भविष्यति? Ye- यदा यदा स्वरसन्धिप्रकरणं प्रचलति खलु, तत्र तत्र सर्वदा स्मर्तव्यं शब्दद्वयं तत्र निश्चयेन आगच्छन्ति। शब्दद्वयम् आगच्छति। प्रथमस्य शब्दस्य अन्ते कः वर्णः वर्तते तद् द्रष्टव्यम्। अग्रिमस्य शब्दस्य प्रथमः वर्णः कः सः सर्वदा द्रष्टव्यः। प्रथमः शब्दः अस्ति हरि, तस्य अन्तिमः वर्णः कः? इकारः अस्ति। Ikarah. यदा यदा प्रथमस्य शब्दस्य अन्ते इ उ ऋ लृ अस्ति चेत् यनादेशः कर्तव्यः। Ikoyanach. Sorry. तथैव अधुना अत्र तु भवेत्, किन्तु अग्रे अग्रे अस्य अभ्यासः भवेत्। सर्वदा द्रष्टव्य प्रथमशब्दस्य अन्ते अकारः अस्ति उत इकारः अस्ति उत एकारः अस्ति। यदि अकारः अस्ति चेत् तत्रापि अग्रे किं वर्तते? ए अ इ उ ऋ इति अस्ति चेत् गुणादेशः। ए ओ ऐ औ इति अस्ति चेत् वृद्धिसन्धि। इतोपि अग्रे गच्छामश्चेत् इवुरुलृ एतेषां पुरतः विषमः स्वरः अस्ति चेत् यणादेशः। प्रथमस्य शब्दस्य अन्ते ए ऐ ओ औ इति अस्ति चेत् तत्र अयादि आदेशः तथा अवगन्तव्यम्। अस्तु, अधुना किं हरि प्लस एतौ इति स्थितिः आसीत्। प्रथमस्य शब्दस्य अन्ते इकारः अस्ति, तस्य पुरतः अच् अस्ति, इकोयनचि। इकः स्थाने डन् भवति कदा? अचि परे सति। अच् अपि अत्र अस्ति इति कृत्वा तत्र इकारस्य स्थाने चत्वारः य व र ल इति आदेशाः प्राप्नुवन्ति। तेषु अपि कः कर्तव्यः? इकारस्य स्थाने स्थानीन्तरतमः इत्यनेन यकारः। तत् प्राप्ते सति अग्रिमं सूत्रम् आयाति। प्लुत प्रगृह्य अचि नित्यम्। किं वदति तत् सूत्रं? प्लुत यदि कश्चन वर्तते अथवा प्रगृह्य संज्ञक कश्चन शब्दः वर्तते, तस्य पुरतः यदि अच् आयाति चेत् तत्र नित्यं प्रकृतिभावः भवति इति अर्थः। अधुना हरि इत्यत्र प्लुत संज्ञा तु नास्ति, किन्तु प्रगृह्य संज्ञा अस्ति। प्रगृह्य संज्ञक हरि शब्दः वर्तते, तस्य पुरतः किं स्यात्? उच्यते यदि अचि वर्तते निमित्तं, अत्र अच् अपि अस्ति चेत् किं? नित्यं प्रकृतिभावः कर्तव्यः इति अर्थः। अस्तु चेत् तत्र प्रगृह्य संज्ञा केन कृता इति चेत् इदुदे द्विवचनं प्रगृह्यम् इति। इदुदे द्विवचनं प्रगृह्यम् अनेन प्रकृतिभावः न भवति। अनेन सूत्रेण प्रगृह्य इति संज्ञा भवति। क्षम्यताम्। अस्तु, अग्रिमम् उदाहरणं विष्णु प्लस इमौ इत्यत्र किं भवेत्? Vishnu. विष्णु प्लस इमौ सामान्यतया किं सूत्रं? Same Ikoyanachi will apply, no? करेक्ट।
Eco Okay, energy will who? be applicable, then it will be Who? negated by Pluta Pragriya Uh, Achinityam. hmm, But that Pragriya Sanya, how it happened? Through Idude Dvivachanam Pragriyam. So hmm, Idude Dvivachanam only does a Pragriya Sanya, but Prakriti hmm, Bhava happens through Pluta Pragriya Achinityam by that sutra. Hmm? hmm, Pluta Saudnya happens by Duradhutecha. Pragriya Saudnya happens by Idude Dvivachanam Pragriyam. Pluta hmm, Saudnyayaha tata Pragriya Saudnyayaha phalam kim? Pluta Pragriya Achinityam anena Prakriti Bhava. प्रत्येकस्य कार्यं भिन्नं भिन्नम् इदुदे द्विवचनम् इति जस्ट प्रगृह्य संज्ञां करोति दुराद्धुतेति इति प्लुतसंज्ञां करोति तयोः प्रयोजनं किं प्लुतप्रगृह्य अचिनित्यम् अनेन प्रकृतिभावः इति अर्थः तथैव गङ्गे अमू गङ्गे इति द्विवचनान्तः शब्दः गङ्गा गङ्गे यदि द्विवचनान्ते यदि एकारः वर्तते चेत् तस्य शब्दस्य प्रगृह्य इति संज्ञा भवति अधुना प्रगृह्य संज्ञक एकारः अस्ति तस्य पुरतः यदि अच् अस्ति अत्र अच् अस्ति तदा नित्यं किं कर्तव्यः प्रकृतिभावः कर्तव्यः प्रतिभावः अत्र सन्धिकार्यं न भविष्यति इति अर्थः चेत् यदा यदा भवन्तः पश्यन्ति हरि एतौ विष्णु इमौ गंगे अमू तत्र सन्धिकार्यं न कर्तव्यम् इति अर्थः तत्र भगवत्पूज्यपादस्य आदिशङ्कराचार्यस्य एकं हरिमीडे इति एकं स्तोत्रमस्ति ब्रह्मा विष्णु रुद्रहुताशौ रविचन्द्रौ इति किमपि श्लोकः मया बहु दिनेभ्यः प्राक् पठितमासीत् हरिमीडे इति सर्च कुर्वन्तु मेलिष्यति तत् स्तोत्रं बहु सुन्दरम् अस्ति तत्र छन्दस् इत्यादिकमपि सुन्दरम् अस्ति हरिमीडे प्रत्येकस्य श्लोकस्य अन्ते हरिम् ईडे ईडे नाम अहं प्रार्थये अहं पूजयामि इति तस्य अर्थः अहं हरिं पूजयामि ईडे स्तुतिं करोमि इति अर्थः भवति कीदृशः हरिः वर्तते तद्विषये सम्यक्तया तैः बहुभिः सन्दर्भैः तत्र हरिमीडे स्तोत्रं रचितं वर्तते उपनिषदां साहाय्येन तैः इदं स्तोत्रं रचितम् अस्तु पश्यन्तु यदा समयं लप्स्यते अधुना अग्रिमं सूत्रमस्ति अदसोमात् इति सूत्रम् अस्य अर्थः कः अस्मात् परौ ईत् उतौ प्रगृह्यसंज्ञा भवति इति अर्थः सरलः अर्थः किम् इति चेत् अस्मद् इति सर्वनाम वर्तते खलु अस्मत् तस्मात् अस्मत् शब्दात् परे यदि दीर्घ इकारः अस्ति अथवा दीर्घ उकारः अस्ति चेत् तस्य प्रगृह्य संज्ञा भवति इति अर्थः सूत्रार्थः तथैव अस्ति खलु तथैव परा विद्युतौ खलु परौ इत् उतौ समीचीनमेव यदि अस्मत् शब्दः वर्तते अस्मत् शब्द संबंधी यदि ईकारः वर्तते अथवा ऊकारः वर्तते चेत् तस्य प्रगृह्य संज्ञा भवति इति अर्थः अस्मत् शब्दे तत्र रूपाणि भवन्ति अस्मत् शब्द संबंधी यदि दीर्घ इकारांत कश्चन शब्दः वर्तते सप्तसु विभक्तिषु अथवा दीर्घ उकारांत कश्चन शब्दः तस्य प्रगृह्य संज्ञा भवति इदं सूत्रं विशेषतया अस्मत् शब्दस्य कृते तैः उपयुक्तं
संपूर्णे पुल्लिंगे अस्मत् शब्दमध्ये अथवा स्त्रीलिंग अस्मत् शब्दमध्ये अथवा नपुंसकलिंग अस्मत् शब्दमध्ये यत्र यत्र दीर्घ इकारांत शब्दः लभ्यते अथवा दीर्घ उकारांत शब्दः लभ्यते तस्य का संज्ञा? प्रगृह्य संज्ञा। प्रगृह्य संज्ञायाः फलं भवन्तः जानन्ति। प्लुत प्रगृह्या अचिनित्यम् इति सूत्रेण प्रकृतिभावः, नित्यप्रकृतिभावः। अधुना भवतां होम्वर्क् भविष्यति, गृहकार्यं किम्? अस्मदिति शब्दः पुल्लिङ्गे भवति खलु, तत्र चालनीयं, तत्र दीर्घ इकारान्त शब्दः कः लभ्यते तः अन्विष्य पृथक् स्थापनीयः। स्त्रीलिङ्गे दीर्घ इकारान्त उकारान्त कः लभ्यते, नपुंसकलिङ्गे दीर्घ इकारान्त दीर्घ उकारान्त कः लभ्यते, तं शब्दं संस्थाप्य वयं श्वः अस्य पुनः विचारं कुर्मः। अस्तु, पुनः एक्साम्पल् तैः दत्तमेव इति कृत्वा अग्रिमम् उदाहरणं पश्यामः। अमी ईशाः, अमी ईशाः। यदि अस्मत् शब्द पुल्लिङ्गे चालयामः चेत् बहुवचनस्य रूपं भवति, प्रथमा विभक्ति बहुवचनस्य अमी इति। असौ इति एकवचनम्, अमी इति बहुवचनम्। अमी ईशाः। अधुना अयम् अमी शब्दः अस्मत् शब्दस्य पुल्लिङ्गस्य बहुवचनमस्ति, पुनः स कीदृशः अस्ति? दीर्घ इकारान्त अस्ति। इत् इति शब्दस्य अर्थः भवति दीर्घ इकारान्त। तस्य का संज्ञा भविष्यति? प्रगृह्य इति संज्ञा भविष्यति। अधुना अस्य अमि इत्यत्र विद्यमानः यः इकारः तस्य प्रगृह्य संज्ञा अस्ति इति कृत्वा तत्र प्रगृह्य संज्ञायाः फलं किम्? प्लुत प्रगृह्य अचिनित्यम्। प्लुत प्रगृह्य अचिनित्यम् इत्यनेन नित्यं प्रकृतिभावः भवति। अधुना संधिकार्यम् अत्र न कर्तव्यम् इति अर्थः। तथैव रामकृष्णौ अमू आसाते। अमु इति द्विवचनम्, अमु इति द्विवचनम्। द्विवचने अपि तत्र दीर्घ उकारः वर्तते, दीर्घ उकारः अस्ति अमू इति। तस्य का संज्ञा? प्रगृह्य संज्ञा भवति। प्रगृह्य संज्ञायाः फलं किम्? अमु प्लस आसाते इत्यत्र संधिकार्यं न भवति इति अर्थः। पुनः सरलार्थः अत्र स्थापितः। अस्मत् शब्दात् परे यदि क्षम्यतां परे इति लिखितं, परक् इति तस्य अर्थः। यदि दीर्घ इकारः अथवा दीर्घ उकारः अस्ति चेत् तस्य प्रगृह्य संज्ञा भवति। अस्मत् शब्दे इति वदामि। अस्मत् शब्दे यदि दीर्घ इकारः दीर्घ उकारः वर्तते चेत् तत्र तस्य शब्दस्य प्रगृह्य संज्ञा भवति इति अर्थः। पुनः किञ्चित् परिवर्तनं करोमि, शब्दान्ते इति करोमि। अस्तु, इदं सूत्रं समापयामि। अमि ईशा इत्यत्र अकस्य वर्णे दीर्घः प्राप्नोति। तत् प्राप्ते सति अधसोमात् इत्यनेन अमि इत्यत्र विद्यमानः यः इकारः तस्य प्रगृह्य संज्ञा भवति। प्रगृह्य संज्ञायाः फलं किं? प्लुत प्रगृह्य अचिनित्यम्। अनेन नित्यः प्रकृतिभावः भवति इति अर्थः। तथैव अग्रिमम् उदाहरणम् अमु आसाते। तत्रापि अमु प्लस आसाते यनादेशः प्राप्नोति। यनादेश प्राप्ते सति अपि अधसोमात् इत्यनेन अमु इत्यत्र दीर्घ विद्यमानः यः उकारः तस्य प्रगृह्य संज्ञा। प्रगृह्य संज्ञायाः फलं किं? प्लुत प्रगृह्य अचिनित्यम्। अनेन नित्यप्रकृतिभावः भवति इति अर्थः। अधुना सूत्रे मात् इति किमर्थं स्थापितम् इति प्रश्नः। एतत् स्पष्टं खलु? एतत् एकवारं पश्यन्तु, स्क्रीन्शाट् यदि आवश्यकं स्वीकुर्वन्तु। अन्यथा मात् किम् इति प्रश्नः अस्ति, तं प्रश्नं प्रति गच्छामः।
अदसोमात् इत्यत्र Adasomat does not concern itself with Dvivachan. Is that right? अधस् शब्द सम न तत्र अधसोमात् हाँ करेक्ट योर अंडरस्टैंडिंग इज करेक्ट Okay, इट कैन बी thank you. द्विवचनम बहुवचनम एनी वचन Any, डजंट okay, ओनली thank you. इकारांत शुड बी उकारांत इट शुड बी मात् किम इति प्रश्नः अधस् शब्द संबंधी मकारो भवेत् इति किमर्थम् उच्यते इति अर्थः अधस् शब्द संबंधी तत्र मकारः भवेत् इति किमर्थम् उक्तम् अमु इत्यत्र मकारः उत्तर इकारः आसीत् तथा अमी इत्यत्र मकार उत्तर इकारः आसीत् तत्र मकारः एव किमर्थं भवेत् इति प्रश्नः मात् अदसो मात् इत्यत्र मात् इति शब्दः स्थापितः खलु मात् नाम किं मकार उत्तर दीर्घ इकारात् मकार उत्तर दीर्घ उकारात् इति उक्तं चेत् तत्र मात् इति किमर्थं स्थापितं कोऽपि इकारः स्यात् दीर्घ इकारः कोऽपि दीर्घ उकारः स्यात् तस्य पूर्वं मात् इति किमर्थं भवेत् इति प्रश्नः अवगतः हमने जो पिछले वाले एग्जाम्पल्स देखे उसमें उन्होंने क्या बताया था अस्मत् ये जो शब्द है ना उसके बाद मतलब उसमें जो आने वाले दीर्घ इकार है दीर्घ उकार है उसके पहले भी म होना चाहिए अवश्यतया उसके पहले म हमेशा होना चाहिए ऐसा क्यों कह रहे हो आप उदाहरण देते हैं अमुके अत्र अमुके इत्यत्र अपि अस्मत् शब्द एव अस्ति अकच् प्राक्तेः एकं सूत्रमस्ति अकच् प्राक्तेः इत्यनेन तत्र ककारः आयाति अस्मत् शब्दस्य कृते एव तेन अमुके इति प्रथमा विभक्ति बहुवचनान्तरूपं भवति अत्र एकारः अस्ति तत्रापि प्रगृह्यसंज्ञा भविष्यति प्रगृह्यसंज्ञां भूत्वा तत्र किं प्रकृतिभावः प्राप्स्यति तत्तु अस्माभिः न इष्टम् इति अर्थः नाम किम् अधसोमात् इत्यस्य अर्थ एवमेव ग्रहणीयः अधस् शब्द संबंधी तत्र मकार उत्तर दीर्घ इकारः स्यात् मकार उत्तर दीर्घ उकारः स्यात् तथैव यदि दीर्घ इकारः दीर्घ उकारः अस्ति तत्पूर्वं मकारः अस्ति चेद् एव तस्य प्रगृह्य संज्ञा भवति इति अर्थः एतत् स्पष्टं यदि अस्ति चेत् पुनः अग्रे सरामः अमुके इत्यत्र तु एकारः अस्ति पुनः प्रश्नः अमुके अत्र इति उदाहरणं भवद्भिः प्रदत्तं किन्तु तत्र तु एकारः अस्ति तत्र दीर्घ इकारः अपि नास्ति दीर्घ उकारः अपि नास्ति चेत् तस्य प्रगृह्यसंज्ञा कथं भवितुम् अर्हति अधसोमात् इति सूत्रमेव तत्र न प्रवर्तते कस्मात् तत्र इकारः अपि नास्ति दीर्घ उकारः अपि नास्ति चेत् तस्य समाधानम् एवं प्रदीयते तत्र इदुदे द्विवचनं प्रगृह्यम् इति सूत्रम् अनुवर्तते तस्य अनुवृत्ति तत्र भवति तेन किं प्रगृह्य संज्ञा प्राप्नोति तत् वारणाय तत् सूत्रस्य अर्थं वारणाय तैः मात् इति पदं स्थापितं यदि मात् इति पदं तत्र न प्रयुङ्क्ते चेत् तत्र किं भविष्यति अमुके इत्यत्रापि प्रगृह्य संज्ञा तेन भविष्यति यतोहि तत्र मकार उत्तर एकारः नास्ति मकार उत्तर इकारः तथा मकार उत्तर उकारस्य एव प्रगृह्य संज्ञा भवेत् इति अस्य अधसोमात् इति सूत्रस्य अर्थः यदि एतत् सर्वं कन्फ्यूजन् कुर्वन् अस्ति चेत् किं स्मरन्तु इदुदे द्विवचनं प्रगृह्यम् इति सूत्रं किं वदति यदि द्विवचनान्त इत् अस्ति द्विवचनान्त ऊत् अस्ति अथवा एत् अस्ति चेत् तत्र प्रगृह्य संज्ञा भवति इति एकः अर्थः अधसोमात् इत्यत्र किम् उच्यते यदि अधस् शब्द संबंधी यदि रूपम् अस्ति चेत् तद् द्विवचनान्त भवेत् बहुवचनान्त भवेत् प्रश्नः नास्ति किन्तु इकारात् पूर्वं मकारः भवेत् उकारात् पूर्वं मकारः भवेत् इति तेषाम् अभिप्रायः
इदुदे द्विवचनम् इत्यत्र द्विवचनम् आवश्यकतया भवेत्। अधसोमात् इत्यत्र मकारः पूर्वम् अवश्यतया भवेत् इति अर्थः। तावदेव। एतदेव अद्य स्मरणे भवेत्। पुनः पश्यामः अस्मिन् विषये यदि संशयाः इतोपि अवशिष्यन्ते चेत् निश्चयेन तम् अधिष्यामहे। प्लुतप्रगृह्य इति एकं सूत्रम् अधीतम्, एकं दूराद्धूते च इति सूत्रम् अधीतं। तस्य सरलः अर्थः यदि संबोधने अस्ति, संबोधने वाक्यस्य यः टी भागः तस्य प्लुतसंज्ञा भवति। प्लुतसंज्ञायाः फलं किं? प्लुतप्रगृह्य अचिनित्यम् इति फलमस्ति। नित्यः प्रकृतिभावः भवति। इदुदे द्विवचनं प्रगृह्यम् इति प्रगृह्यसंज्ञासूत्रं वर्तते। अधसोमात् इत्यपि प्रगृह्यसंज्ञासूत्रं वर्तते। प्रगृह्यसंज्ञायाः फलं किम् इति चेत् प्लुतप्रगृह्य अचिनित्यम् इति। अत्र अधसोमात् इत्यस्य उदाहरणं तैः प्रदत्तम्। अमी ईशा। अमी ईशा इत्यस्य अर्थः कः? अमी ईशाः एते ईश्वराः इति अर्थः भवति। एते सर्वेपि ईश्वराः सन्ति इति अर्थः। रामकृष्णौ अमू आसाते इत्यस्य आसाते इत्यस्य अर्थः कः उच्यते? उपविशत इति। रामकृष्ण, राम अपि उपविष्टः, कृष्णः अपि उपविष्टः इति। मात् किम् अमुकेत्र? असति माद्ग्रहणे एकारो अपि अनुवर्तेत। नाम अत्र अनुवर्तेत, एकारस्य अपि अनुवर्तनं भवति। कस्मात् सूत्रात्? इदुदे द्विवचनं प्रगृह्यम् इति सूत्रस्य अनुवृत्ति अत्रापि भविष्यति। माद्ग्रहणे कृते मकारात् अव्यवहित परस्य एकारस्य अभावान् न अनुवृत्तिः इति। तत्र मात् इति शब्दस्थापनेन एकारस्य अनुवृत्तिः न भविष्यति इति कृत्वा मात् शब्दः तैः स्थापितः इति अर्थः। अस्तु, एतावता स्पष्टं। टिप्पणीत्रयमपि पश्यामः। अधःशब्दसम्बन्धिनः मकारात् इत्यर्थः। अधःशब्दसम्बन्धिनः अस्मात् इत्यस्य अर्थः कृतः। अस्मात् इत्यस्य अर्थः कः? अधःशब्दसम्बन्धी यः मकारः वर्तते तस्मात् इत् उत् यदि अस्ति चेत् सः इत् उत् प्रगृह्यसंज्ञौ स्तः इति अर्थः। अस्तु, एतत् पुनः पुनः पठन्तु। यदि समस्या भवति चेत् ग्रुप् मध्ये अथवा साक्षात् प्रष्टुं शक्यते। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो हरि ओम। नमो नमः। धन्यवादः महोदय। पुनर्मिलामः। धन्यवादः महोदय। श्वः वर्गः भविष्यति वा? भविष्यति।